मयि तु त्वयि चारण्यमाश्रिते धीमान् स्वर्गं गतो राजा सताम सतां मतः निष्क्रान्तमात्रे भवति सह सीते स लक्ष्मणे दुःखशोकाभिभूतस्तु राजा त्रिविधम् अभ्य अभ्यगत अभ्यगात् उत्तिष्ठ पुरुष व्याघ्र प्रियता मुद अहम छायम च शत्रुघ्नः पूर्वमेव कृतोदकौ प्रियेण किल दत्तं हि पितृलोकेषु राघव अक्षयं भवतीत्याहुः भवां शैव पितुः प्रियः त्वामेव शोचस्तव दर्शने त्वय्येव सकामनिवर्त्य बुद्धिं त्वया विहीनस्तव शोकरुग्णास् त्वां संस्मरन्नेव गतः पिता ते इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे द्वयुत्तरशततमः सर्गः